हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवहजातवेदो लक्ष्मीवनपदामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपभ्रये श्रीर्मार्देयं कंसोऽस्मितां तामिहोपभ्रये श्रियं चन्द्रां प्रभासां ज्येष्ठां आलक्ष्मीनाशयाम्यभूतमेयुहात् गन्धद्वारां दुराधर्षां नित्यपुष्टामिहोपभ्रये श्रियं मनसा कामाहुतिं रमेण प्रजाभूता मयि सम्भवा प्रणतः श्रियं वासय मे कुले मातरं पद्मपायिनी आपश्य जलसिद्धानि चिकीतव समीपे